श्रीलक्ष्मीनृसिंह अष्टोत्तरशतनामस्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रसर्वाद्भुतः श्रीमान् योगानन्दः त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननपरब्रह्म च अघोरो घोरविक्रमः ज्वलन्मुखोज्ज्वालमाली महाज्वालो महाप्रभुः निटलाक्षः सहस्राक्षो दुर्निरीक्षप्रतापनः महादंष्ट्रायुधप्राज्ञः चण्डकोपी सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंशुमारः त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्च अच्युतः कविमाधवः अथोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नगास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महादन्तः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोऽथ शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्गः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकामो द्विरूपभृत् परमात्मा परञ्ज्योतिः निर्गुणश्च नृकेसरे परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंह सर्वात्मा धीरप्रह्लादपालकः इदं श्रीमन्नृसिंहस्य नाम्नाम् अष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् इदं श्रीमन्नृसिंहस्य नाम्नाम् अष्टोत्तरं शतम् त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् इति श्रीलक्ष्मीनरसिंह अष्टोत्तरशतनामस्तोत्रम्।